स्वाधीनत्रिविधचेतनाचेतनस्वरूपस्थितिप्रवृत्तिभेदम् क्लेशकर्माद्यशेषदोषासंस्पृष्टम् स्वाभाविकानवधिकातिशयज्ञान बलैश्वर्य वीर्य शक्तितेजःसौशील्य वात्सल्यमार्दवार्जव सौहार्द साम्य कारुण्यमाधुर्य गाम्भीर्यौदार्य चातुर्य स्थैर्य धैर्य शौर्य पराक्रम सत्यकाम सत्यसङ्कल्प कृतित्व कृतज्ञताद्यसङ्ख्येय कल्याणगुणगणौघमः।